अला चंद्रम् च दशमं तु विना एकम् एकादशम धनपतिं द्वादशम तु कजाननं द्वादशेतानि नामानि त्रिसंजम् घरपणे नरक न च विक्न भयं दश्य प्रभो विद्यार्थी लभते विद्यम् धनार्थी लभते धनम् पुत्रार्थी लभते पुत्र मोक्षार्थी लभते गतिम् जपे गणपतिस्तोत्रं षड् फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्य लिखित्वा यः समर्पयेत् द्या गणेशस्य प्रसादतः ॐ विघ्नविनायकाय नमः प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यमायु कामार्द्रसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिञ्ज्याक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठविकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं गदाष्टमम् नवमं फालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशहितानि नामानि त्रिसंय पटेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्याम् धनार्थी लभते धनम् पुत्रार्थी लभते पुत्र मोक्षार्थी लभते गतिं जपे गणपतिस्तोत्रं षड्भिर्मास्यैफलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्थावे गणेश प्रसादता ओ विघन विनायक नम प्रणम शिसा दौरीपुत्र विनायक पतावासं स्मरे नित्यमायुः कामार्थसिद्धये प्रघमं वक्रतुंडं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिञ्जाक्षं गजवस्त्रं चतुर्थकम् लम्बोदரம் पंचमं च षष्ठ विकटमेव च सप्तमं विघ्नराजं च धोम्रवर्णं तदाष्टमं नवमं फालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशहितानि नामानि त्रिसंयपटेन्नर न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनम् पुत्रार्थी लभते पुत्रा मोक्षार्थी लभते गतिं जपे गणपतिस्तोत्रं षड् बिर्माश्व फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणे लिखिशे तरह विद्या भवे सर गणेश प्रसाद ओ विनायक